हरि ओम भगिनी। नमस्ते महोदय। नमस्ते। ओम श्री गुरुभ्यो नमः। हरिः ओम। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानं वैवस्वताख्यमनुपुत्र नभागजातनाभागनामकनरेन्द्र सुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च सनृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेताद् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तधत दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो कृत्याञ्च तामसि धरां भुवनन्दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन्वधावीत् धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्ददैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषिः विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः। इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। उत्तमं भगिनी, वेरी नाइस रेसिटेशन। धन्यवादः महोदय। नमस्ते महोदय। नमस्ते भगिनी।
अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभाकनामकनरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्तैव देव न चिरादभृताः प्रसादम् येनास्य नाचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सत्त्वादशी व्रतमथो भवदर्चनार्थम् वर्षन्तधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञात्थ पारणमुहूर्तसमाप्तिखेतात् पारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदद्धदिव्यदृशा विजानन् क्षिप्यन् कृथो धृतजडो विततान कृत्याम् कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नवताच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वै ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदाधकिला शिशोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषो विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Uttamam Bhagini, very nice chanting, no corrections. Thank you. Vasanta Gangadharan Bhagini. नमस्ते महोदय। Namaste Bhagini. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजात नाभागनामगनरीन्द्र सुतोऽम्बरीषः
तार्णवावृतमहीतयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव विदन्वतोऽस्य भक्त्यैव देव न चिरादपृथा प्रसादम् येनास्य याचनमृतेभ्यभिरक्षणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी वृथमतो भवतर्चनार्थम् वर्षन् तथौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान्पि तेषु विसृजन् पशुषष्टिकोटिम् तत्रातपारणदिने भवतर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेते भोक्तुं वृतस्य सनृपेण भरार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथपारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तथा दिव्यतृषा विजानन् क्षिप्यन् कृतो कृतचटो कृत्यां च तामसि धरां भुवनन्तहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नपता च कम्पे त्वद्भक्तबाधमविवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिवन्वधावीत् धावन्नशेष भुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः सौर्वैययौ स च भवन्तमवन्ददैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषे ननुभक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याख्यं परीशपतमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवतस्त्रमसावनौषीत् चक्रे कते मुनिरधात खिलाशिषोष्मै त्वद्भक्तिमाकसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रथोऽभूत् सायुज्यमापसत्समां भवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Very nice chanting, Bhagini. Da and ta, you have to work on those two. Dakara, takara, and shakara and chakara. These things you have to work on. And can you repeat third shloka, first pada once? तद्वादशी वृथमतो भवतर्चनार्थम् Dwadashi. वर्ष No, correct. And fourth shloka, third pada. भोक्तु वृतस्य सनृपेण परा Vritashi. I heard it like Vra, so I asked you to repeat it. That's all, Bhagini.
These two you have Thank to take care. Dakara, takara. Astu? धन्यवादः महोदय. धन्यवादः. नमस्ते महोदय. नमस्ते भगिनी. ओम श्री गुरुभ्यो नमः. हरिः ओम. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम्. वैवस्वताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव. त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम्. येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततारसहस्रधारम्. सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे. पत्न्या समं सुमनसा महती वितन्वन् पूषान् द्विजेषु विसृजन् पशुषष्टिकोटिम्. तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे. भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन्. राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण. प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो वितता न कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष नृपतिर्न पदाच्च कम्पे. त्वत्भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन्वधावीत्. धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम्. कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव. भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानः मृषेननु भक्तदासः. ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन्. तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत्. चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन्. राजा प्रतीक्ष्य मुनिमेकसमामनश्वान् सम्भोज्य साधु तं ऋषिर्विसृजन् प्रसन्नं. भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत्. सायुज्यमाप च समां पवनेश पायाः. इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम्. नारायणाखिलगुरो भगवन्नमस्ते. नारायणाखिलगुरो भगवन्नमस्ते. Very nice chanting, Bhagini. One clarification, 10 sloka, first pada. राजा प्रतीक्ष्य मुनिमेकसमामनश्वान्. Nashwan, no?
Na is also Dirgha. राजा प्रतीक्ष मुनिमेक समामना राजा प्रतीक्ष मुनिमेक समामनाश्वान् Astu. That's all, Bhagini. Dhanyawad. धन्यवाद महोदय Hari Om, Bhagini. नमस्ते महोदय। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महति वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजटो विततान् कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वदावीत् धावन्नशेष भुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् ह्याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषिर्विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।
उत्तमं भगिनी, नो करेक्शन्स्. धन्यवादः. धन्यवादः. नमस्ते महोदय. नमस्ते भगिनी. यस्, प्लीज स्टार्ट. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देवन चिराद पृथा प्रसादम् येनास्य याचनमृतेऽप्यभिरक्ष्यणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वासस्य मुनिना भवनं प्रपेदे भोक्तौ वृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्त समाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् कृथोद्धृतजटो विततान कृत्यां च तामसिधरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतेर्न पदा च कंपे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु धिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनुभक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदातखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेश पायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते. उत्तमं भगिनी, वेरी नाइस. थैंक यू. नमस्ते महोदय. नमस्ते भगिनी. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीतैतोऽपि रेमे
त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशीवृतमथो भवदर्शनार्थम् वर्षन्तधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतिर्वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारनदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुव्रतश्च सनृपेण परार्थिशीलग मन्दं जगाम यमुनां नियमान् विधास्यन् राज्ञाथ पारनमुहूर्त समाप्तिखे खेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्ततथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतेर्न पदाञ्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु भियास पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कक्कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्ततैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानगमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गदे मुनिरधात खिलाशिषौस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः यथि श्रीमन्नारायणे अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Very nicely chanted, Bhagini. Small clarifications. Third shloka, first pada. Sorry, Bhagavande. Third shloka, first pada. सद्वादशी व्रतमथो भवदर्शनार्थम्. Vrata. I heard it like vrata, so I asked you to repeat again. Same shloka, fourth pada. पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम्. Kotin, not Mahapranal. Then last one, sixth shloka, second pada. अग्रेऽभिवीक्ष्य नृपतेर्न पदाञ्च कम्पे. There is no nakara, padacha it is. पदाच, okay, sorry. Okay. अग्रेऽभिवीक्ष्य नृपतेर्न पदाच्च कम्पे. अस्तु भगिनि, धन्यवादः. धन्यवादः. नमस्ते महोदय.
Namaste, Bhagini. ॐ श्रीगुरुभ्यो नमः हरि ओम् ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्र सुतोऽम्बरीषः सप्तानवावृतमही दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्न मना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिराद वृथाः प्रसादम् येनास्य याचनमृतेभ्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सत्त्वादशी व्रतमथो भवतर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना हवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्त समाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशाभिजानन् क्षिप्यन् क्रुधो धृतचटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्ती अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान् वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदा दखिलाच्छिशोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेक समामनाश्वान् सम्भोज्य साधु तमृषि विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Uttamam, Bhagini, no corrections. But in the fifth shloka, third pada, can you repeat it once? प्राप्तो मुनिस्तदतथ दिव्यदृशाभिजानन् What you can do, prapto munista,
you can, takara you include it. Munista, datha divya you can separate it. That way that takara repeating sta and da will not get mixed up. Prapto munista datha divya drishabijanan. Okay, Mahoday, thank you. Astu Bhagini, धन्यवादः. Dhanyawad. नमस्कारः महोदय। नमस्ते भगिनी। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम्। वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्र सुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृतः प्रसादम् येनास्य याचनभृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् तत्सद्वादशौ व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तो वृतस्य स नृपेण परार्तिशीलः बन्धं जगाम यमुनान् नियमान् विधास्यन् राज्ञातपारण मुहूर्त समाप्ति खेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशाभिजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्याञ्च तामसी धरां भुवनं दहन्ती अग्रेऽभिवीक्ष्य नृपतिर्नपदा च कम्पे तद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिवन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घय तीत्यपास्तः सर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवन्त हमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेक समामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं तयि ततोऽपि दृढं व्रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते, नारायणाखिलगुरु भगवन्नमस्ते। Very nice chanting, Bhagini. Small clarifications. Second shloka, second pada. भक्त्यैव देव नचिराधभृताः प्रसादम्. The da is there, no? Nachirada. That you have to say it completely. Can you try once again? भक्त्यैव देव नचिराधभृताः प्रसादम्. Astu. Third shloka, first pada. सद्वादशो व्रतमथो भवदर्चनार्थम्. Correct.
7th shloka, 4th pada, same way. कः का फोर्थ पद सर्वय्ययौ स च भवन्तमवन्दतैव Sharvai, shakara. शर्वय्ययौ स च भवन्तमवन्दतैव Ha. And then 8th shloka, 2nd pada. प्रोचे भवान् हमृषेननुभक्तदासः Pavana. Correct. Astu Bhagini. Dhanyavadah. धन्यवादः. Namaste Bhagini. नमस्ते महोदय। Namaste. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्वदाख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तानवावृतमहीदयितो विरेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृता प्रसादं येनाशयाच्चनमृदेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारं सत्त्वादशी व्रतमतो भवतर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां विशेषु विसृजन् पशुषष्टिकोटिं तत्रातपारनदिने भवतर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रभेदे वोक्तुवृदश्च स नृपेण परातिशीलः मन्दन् जगामयमुनिमान् विधास्यन् राज्ञात्तपारनमुहूर्तसमाप्तिखेदात् वारैव पारनमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशा विजानन् क्षिप्यन् कृदोत्तृदजटो विततान कृत्याञ्च तामसिधरां भुवनन्दहन्तीम् अग्रे विवीक्ष्य नृपति नभता च खम्भे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमभिदे गतवान् विरिञ्चम् कक्कालचक्रमदिलङ्घयदित्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानहमृषेणानुभक्तदासः ज्ञानन्तवश्च विनयान्वितमेव मान्यं याह्यम्बरीषभत्पदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरथा तदखिलाशिषोऽस्मै त्वद्भक्तिमागसिकृते विकृपां शंसन् राजा प्रतीक्ष मुनिमेघ समामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि तदोऽभिदृढं रतोऽभूत् सायुज्यमाप स च मां भवनेशपायाः इति श्रीमन्नारायणीये त्रयस्त्रिंशत्तमं दशकं अम्बरीषोऽप्याकणन् नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Uttamam Bhagini. Can you tell the title name? Title name. अम्बरीषोपाख्यान. Ha, Ambarishopakhyan. Dhanyavadah Bhagini. धन्यवादः.
नमस्ते भगिनी. नमस्ते महोदय. Please start. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम्. वैवस्वताख्यमनुपुत्रनभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव. त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम्. येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम्. सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे. पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम्. तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे. भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन्. राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण. प्राप्तो मुनिस्ततः दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततानकृत्याम्. कृत्यां च तामसिद्धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे. त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनि मन्वधावीत्. धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम्. कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव. भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवान् हमृषेणनु भक्तदासः. ज्ञानं तपश्च विनयान्वितमेव मान्यं याह्यम्बरीश पदमेव भजेति भूमन्. तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत्. चक्रे गते मुनिरदादखिल शिशोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन्. राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषि विसृजन् प्रसन्नम्. भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः. इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं. नारायणाखिलगुरो भगवन्नमस्ते. नारायणाखिलगुरो भगवन्नमस्ते. Well chanted, Bhagini. Two clarifications. 9th shloka, third pada. 9th, 3rd. चक्रे गते मुनिरदादखिलाशिशोऽस्मै. And 10th shloka, first pada. राजा प्रतीक्ष मुनिमेकसमामनाश्वान्. Well, Bhagini. Astu. धन्यवादः. धन्यवादः महोदय. हरि ओम भगिनी. Namaste, Manu. Namaste, Bhagini. I'm sorry. Am I audible, Mahoday?
Yes, yes, please chant. Can I start, Mahodaya? Yes. ॐ श्री परमात्मने नमः अथ श्री Bhagini, this is Narayaniyam 1-1 session. Yes. Narayaniyam 1-1 session, Bhagini. 33rd yes, yes. Dashakam. अथ श्रीमन्नारायणीयं त्र्यस्त्रिंशत्तमं दशकम् अम्बरीशोभाख्यानं वैवस्यताख्यमनुपुत्रनभागजात नाभागनामकनरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृतः प्रसादम् येनास्य याचनमृतेभ्यभिरक्षणार्थम् चक्रं भवान् प्रविदतार सहस्रधारम् सद्वादशी व्रतमथो भवतर्चनार्थं वर्षन्तधौ मधुवने यमुनोपकण्ठे भज्ञा समं सुमनसा महतीं वितन्वन् पूजां त्विदेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारनदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारनमुहूर्तसमाप्तिखेदात् वारैव पारनमकारि भवत्परेण प्राप्तो दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजडो विदतान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शूलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चं कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानमुकृषे ननु भक्तदासः ज्ञानन्तवश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमनि तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवतस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमासि कृते विकृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुनं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं रतोऽभूत् सायुज्यमाप च समां पवनेश पायाः इति श्रीमन्नारायणीयम् अम्बरीशोभाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Very nicely chanted, Bhagini. Small clarifications. Yes. First shloka, first pada. वैवस्त्यताख्यमनुपुत्र नभागजात Swa, sa plus swa, vaivasvatakya. वैवस्व
Ha. Okay. Yes, And every then time. This why was I'm sorry. ha. Third shloka, third pada. Patnya samam Ah. sumanas. Patnya samam. Patnya, you Patnya. said it like patnya, so I asked you to repeat. That's Okay, patnya. all. Sixth shloka, fourth pada. Krityanalam shulabhayan munimanvadhavit. Shalabhayan. Krityanalam shalabhayan munimanvadhavit. Yes, yes. Ha. Eighth shloka, second pada. Proche bhavana humrushena nubhaktadasah. Bhavana hamrishe, hakara, hamrishe. What am I saying? Proche Hamrishe. bhavana humrush. Nahamrishe. Nahamrishe. Right? Bhavana hamrishe. Oh, it should be like that. Bhavana hamrishe. It should be skipped Ha. like that. Sorry, Mahodaya. Proche bhavana hamrishe. Right? Ha. Yes. Okay. धन्यवादः भगिनी. धन्यवादः महोदय. धन्यवादः.